श्रीकृष्णत्वत्पदोपासनमभयतमं बद्धमित्यार्थदृष्टेः मर्त्यस्यात्तस्य मन्ये व्यपसरते भयं येन सर्वात्मनैव यत्तावत्तत्प्रणीतानिह भजनविधीनास्थितो मोहमार्गे धावन्नप्यारुसाक्षस्खलति न क्वचिद्देवदेवाखिलात्मन् भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तरिह परतरे त्वय्यसावर्पयामि जात्यापि च स्वपाकस्त्वयि निहितमनः कर्म वागीन्द्रियार्थ प्राणो विश्वं पुनीतेन तु विमुखमना त्वत्पदाद्विप्रवर्यः भीतिर्नामद्वितीयाद्भवति ननु मनः कल्पितं तद्वितीयम् तेनैक्याभ्यासशीलो हृदयमिह यथाशक्तिबुद्ध्या निरुन्ध्याम् माया विद्धेतु तस्मिन् पुनरपि न तथा भाति मायाधिनाथम् तं त्वां भक्त्या महत्या सततमनुभजनीश भीतिं विजह्याम् भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाद्य पुण्यभाजां श्रियैव जगति श्रीमतां सङ्गमेन तत्सङ्गो देवभूयान् मम खलु सततं तन्मुखादुन्मिषद्दि त्वन्माहात्म्यप्रकारैर्भवति च सुदृढा भक्तिरुद्धूतपापा श्रेयो मार्गेषु भक्तावधिकबहुमतिर्जन्म कर्माणि भूयो गायन् क्षेमाणि नामान्यपि तदुभजत प्रधृतं प्रधृतात्मा उद्यद्धासः कदाचित् कुहचिदपि रुदन् क्वापि गर्जन् प्रगायन् उन्मादेव प्रणृतन्नैकुरु करुणां लोकबाह्यच्चरेयम् भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगार्येन् मत्स्यान् मित्राणि शत्रूनपि अमितमतिस्त्वन्मया ज्ञानमाने त्वत्सेवायां हि सिद्ध्येन्मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदं विनैव नो मुह्यन् क्षुत्पुराद्यैर्भवसरणिभवैस्त्वन्निलीनाशयत्वात् चिन्ता सा तत्यशाली निमिषनवमपि त्वत्पदादप्रकम्पः इष्टानिष्टेषु तुष्टिव्यसनविरहितो मायकत्वावबोधात् ज्योत्स्नाभिस्त्वन्नखेन्दोरधिकशिशिरितेनात्मना सञ्चरेयम् भूतेष्वेषु त्वदैक्यस्मृतिसमधिगतौ नाधिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिसुकृपाद्विष्टु भूयादुपेक्षा अर्चायां वा समर्चा कुतुकमुरुतरश्रद्धया वर्धतां मे त्वत्संसेवी तथापि द्रुतमुपलभते भक्तलोकोत्तमत्वम् आवृत्य त्वत्स्वरूपं क्षितिजलमरुदाद्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावलिविवशगतीन् दुःखजाले क्षिपन्ति त्वन्माया मा विभून्मामयि भुवनपते कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिरेवेत्य वदति विभो सिद्धयोगी प्रबुद्धः दुःखान्यालोक्य जन्तुस्वरमुदितविवेकोऽहमाचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकथाद्युद्भवद्भक्तिभूमा
మాయామేనాం తరిత్వా పరమసుఖమయే త్వత్పరే మోదితా హే తస్యాయం పూర్వరంగ పవనపురపతే నాశయా శేషరోగాన్.